अभिवादये अहमस्मि सत्यप्रिया अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणे अस्मिन् अथ वार्ताः अद्य अशेषेपि देशे दशहरा पर्व सश्रद्धं सोल्लासं च समायोज्यते अवसरेऽस्मिन् सर्वेषां जनानां दृष्टिः लखनऊ नगरे ऐशबाग रामलीलायां भविष्यति यतोहि प्रधानमन्त्री नरेन्द्र मोदी अवसरेऽस्मिन् अस्याम् ऐतिहासिक रामलीलायां रावणवध दृश्यम् अवलोकयिष्यति प्रधानमन्त्री प्रथमं वारं लखनऊ नगरे दशहरा उत्सवे समुपस्थास्यति पर्वावधौ आतंकवादिनां असामाजिक तत्वानां च कुप्रयासस्य आशंकाम् अभिलक्ष्य अतितरां जागरूकतां संधारयितुं केन्द्र प्रशासनेन राज्य शासनानि निर्दिष्टानि कामपि अप्रिय घटनां वारयितुं सार्वजनिक स्थलेषु धार्मिक स्थलेषु च अतिरिक्त सुरक्षाबलानां नियोजनार्थं गृह मन्त्रालयेन परामर्शः प्रदत्तः दिल्ली मुंबई चेन्नई बेंगलुरु हैदराबाद नगराणि समेत्य महानगरेषु अतिसतर्कतां संधारयितुं आरक्षि बलानि निर्दिष्टानि सन्ति केन्द्रीय गृहमन्त्री राजनाथसिंहः अब्रवीत् यत् केन्द्रप्रशासनं भारतस्य सम्मानेन सह कीदृग्विधमपि सामञ्जस्य नैव विधास्यति लखनऊ नगरे भाजपा कार्यकर्तृणां सम्मेलनमेकं सम्बोधयन् असौ व्याहरत् यत् लक्ष्यकेन्द्रिताक्रमणेन भारतस्य छविः भूयोऽपि दृढा सञ्जातास्ति दिल्ल्यां संस्कृत एंड यूरोप इति विषये समायोजितस्य द्विदिवसीयान्तर्राष्ट्रिय सम्मेलनस्य अन्तिमे दिने भारतं समेत्य आर्मेनिया पोलैंड इटली जर्मनी बल्गारिया रोमानिया देशानां प्रथितैः प्राच्यविद्या विद्वद्भिः स्वीय सारगर्भित शोधपत्रैः यूरोपीय भाषाणां संस्कृत भाषायाः तमध्ये सम्बन्धाः भाषाविज्ञानदृष्ट्या प्रस्तुता समापन सत्रे डॉक्टर मुरली मनोहर जोशी वर्येण आधुनिक गणित भौतिक शास्त्र रसायन शास्त्रादि विषयेषु संस्कृत भाषायाः प्राचीन ग्रंथानां संदर्भः प्रतिपादितः नहं वसामि वैकुंठे योगिनं हृदयेन च संस्कृतं तत्र वदन्ति तत्र तिष्ठामि नारद And the interaction between the Sanskrit and other languages, Sanskrit and other cultures. The Sanskrit literature was initiated all these aphorisms long, long back. Vasudeva Kutumbakam, Ekam Sad Vipra Bahudha Vadanti. I was happy being from Romania to be assimilated to that West, and even he asked me to start. केन्द्रीय जलायोगस्य अध्यक्षस्य जी एस झा वर्यस्य नेतृत्वे एकम् उच्चस्तरीयं प्रविधिपटुदलं तमिलनाडु राज्यस्य तंजावूर तिरुवारूर नागपत्तनम क्षेत्राणां पर्यवेक्षणार्थं यात्रां व्यदधात् पर्यवेक्षणानन्तरं विभागीय अधिकारिभिः सह परामर्शं विधाय अनेन दलेन स्वीयाख्यापनं प्रस्तोष्यते तेलंगाना राज्ये एकविंशति संख्याकानां नूतन जनपदानां संरचनार्थं सर्वाः सज्जताः पूर्णतां नीताः एतदर्थम् अद्य औपचारिकरीत्या घोषणा विधास्यते केन्द्रीय सूचना प्रसारण मंत्री कर्नल राज्यवर्धन सिंह राठौरः अब्रवीत् यत् अनुशासन कठोर परिश्रम आत्मविश्वास माध्यमेन युवभिः स्वीय जीवने साफल्यम् अधिगन्तुं शक्यते तेनोदीरितं यत् एनसीसी बलं जीवने अनुशासनं शिक्षयति ब्रिटिश मूलस्य अर्थशास्त्रिणे ओलिवर हट वर्याय अथ च फिनलैंड देशस्य वेक्ट हॉमस्ट्रम वर्याय ऐषमः अर्थशास्त्रस्य नोबेल पुरस्कार प्रदानार्थम् उद्घोषितम् विनिर्माण क्षेत्रे केचन परिष्कार कारणात् अगस्त मासे औद्योगिकोत्पादने परिष्कारः सञ्जातः परिष्कारस्य अनन्तरमपि वृद्धिमितिः न्यूना वर्तते शारीरिक रूपेण अक्षम सैनिकानां निवृत्तिवेतने व्यवकलन सम्बद्धं सञ्चारमाध्यमीय वृत्तम् उच्चाधिकारिभिः प्रत्याख्यातम् अक्षमता निवृत्ति वेतने प्रतिशतम चतुर्दश तो त्रिशन्विता वृद्धि विहिता अस्ति राष्ट्रीय स्वयंसेवक संघस्य स्वयंसेवकाः अद्य स्वीय स्थापना दिवसावसरे स्वीय गणवेशं विहाय नूतन परिधानानि धारयिष्यन्ति दशहरा पर्वावसरे परिवर्तनमिदं विहितम् अस्ति दशहरा पर्वावसरे राष्ट्रीय स्वयंसेवक संघेन प्रतिवर्षं शस्त्र पूजा समायोज्यते
ऐषमः अपि संघस्य विभिन्नेषु क्षेत्रीय कार्यालयेषु स्वयंसेवकैः षष्ठपूजनम् अनुष्ठास्यते। अद्य अन्ताराष्ट्रिय बालिका दिवसः समायोज्यते। लैंगिक समानतायाः प्रवर्तनम् अस्योद्देश्यमस्ति। अद्य नागपुरे षष्ठीतमः धर्मचक्र प्रवर्तन समारोहः समायोज्यते। षष्टिवर्षपूर्वम् अस्मिन्नेव दिने डाक्टर भीमराव अम्बेडकरेण बौद्धधर्मः अङ्गीकृतः आसीत्। वार्ता संस्करणमेतत् सम्पद्यते। अधुना अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।